उत्तमं मङ्गलाचरणं कुर्मः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्य अनघागुणाः सेव्यतामक्षयो धीराः श्रीयजामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद् पठितं तद् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य कोशग्रन्थस्य प्रथमकाण्डस्य प्रथमवर्गस्य स्वर्गवर्गस्य शब्दान् पठन्तः स्मः, श्लोकान् पठन्तः स्मः। तत्र पञ्चपञ्चाशः श्लोकः, चतुष्पञ्चाशश्च पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः। तत्र अग्नेः विविधेषु नामसु लोहिताश्वो वायुसखः, शिखावानाशु क्षणिः, शिखावान् आशु शुक्षणिः, हिरण्यरेताः हुतभृक्दहनो हव्यवाहनः इति पद्यं तत्र पठितम्। अद्य तावत् वयं अग्नेः कानिचन नामानि अवशिष्टानि यानि सन्ति तानि पठामः। पञ्चपञ्चाशस्य च पाठस्य पुनः अस्माकं क्रमे अत्र आरम्भः भवति। हम्म। सप्तार्चिर्दमुनाः शुक्रचित्रभानुर्विभावसुः शुचिरपित्तम् इति। ततः बडवाग्नेः त्रीणि नामानि पादान्तरेण पठिष्यन्ते। और्वस्तुवाडवो बडवानवः इति। सप्तार्चिर्दमुनाः इति पश्यामि। अपि च अस्तु, अद्य समयाभावात् पूर्वसिद्धतां कर्तुं न शक्तः। अतः भवद्भिः सह मिलित्वा पठामि। यद्यपि तथैव करोमि सर्वदा, परन्तु पूर्वं किञ्चिदपि द्रष्टुं समयं न लब्धवान्। तथापि अस्तु, मिलित्वा पठामः। महोदय, पुस्तके संख्या का अस्ति श्लोकस्य? पुस्तके श्लोकसङ्ख्या षट्पञ्चा 6, 7 and until to the right and until along with 15 षट्पञ्च षट्पञ्चाशत् अस्ति। next will be going to अस्तु। न न तदेव लिखितं किल न न, तत् पूर्वमपि परिवर्तयामि, अत्र परिवर्तितम्। अस्तु अस्तु प्राक्तनं पुटस् अस्ति। पञ्चपञ्चाशत् श्लोकः, एषः हम्म, हम्म। षट्पञ्चाशत् श्लोकः। अस्तु अस्तु तदेव अस्तु। आम्, तथा। हम्म, तर्हि सप्तार्चिः इति खलु अग्रिमं नाम। सप्तार्चिः, सप्तार्चिः। दमुनाः शुक्रचित्रभानुः। पश्यामः, व्याख्याम् अनुसरामः। अस्तु, अत्र खण्डनविषयः कश्चन अस्ति, ततः क्षणमेकम्। एतत् सर्वं खण्डनभूतमेव। अत्र पश्यन्तु, इतः सप्त अर्चिषः यस्य। हम्म, नाम अर्चिषः नाम तत्र अग्निशिखा भवति खलु। परन्तु सप्त अर्चिषः इति बहुवचने कथं प्रयुङ्क्ते? अर्चिः, अर्चिषि, अर्चींषि इति न भवति वा? नपुंसकलिङ्गे न भवति वा? पश्यामि। अर्चिः, अर्चि, अर्चि, अर्चिष्। ओ, स्त्रीलिङ्गे। नपुंसकलिङ्गे शोभा, स्त्रीलिङ्गे अग्निज्वाला। सम्यक्, तर्हि तु सम्यक्। तत्रापि षकारान्तः सकारान्तः मूलतः। अर्चिस्, अर्चिस्, अर्चिः, अर्चिषौ, अर्चिषः। तथा सम्यक्। स्त्रीलिङ्गे एव अग्निशिखार्थः, नपुंसकलिङ्गे तु शोभा इति अर्थः। अस्तु, तर्हि सप्त अर्चिषः सन्ति यस्य, नाम अग्निशिखा विशेषः। हिन्द्यां वदन्ति लपट, 7 लपटें हैं जिसकी। काली, कराली, मनोजवा, सुलोहिता,
पंचमी अस्ति सुधूम्रवर्णा, षष्ठी अस्ति स्फुलिंगिनी, सप्तमी अस्ति विश्वदासा। विश्वदासाख्याः नाम इमाः आख्याः सन्ति आसां सप्तानाम् अर्चिषाम्। नाम सप्तवह्नेर्जिह्वाः, अस्य सप्तजिह्वाः वर्तन्ते। अग्निशिखाः जिह्वारूपिण्यः अग्निशिखाः वर्तन्ते इति भावः। सप्तार्चिः पावके पुंसि क्रूरचक्षुषि च त्रिषु। नाम पावकार्थे सप्तार्चि इति शब्दः पुल्लिङ्गे, क्रूरचक्षुः इत्यर्थे तु त्रिषु त्रिषु अपि लिङ्गेषु भवति। क्रूरचक्ष्वर् क्रूरचक्षुषा अत्र किं विवक्षितं तद् द्रष्टव्यम्। कश्चन जनः वा अथवा यस्य चक्षुषि क्रौर्यं भवति तद्वा, अथवा यस्य चक्षुः एव क्रूरं भवति तद्वा, तत् चिन्तनीयम्। हा, अग्रिमः शब्दः कः अस्ति? दमुनाः इति खलु। तर्हि तत्र किं? आं महोदय, हा, दमुना। दमुनाः विसर्गः अपि अस्ति खलु, प्रथमविभक्तेः एकवचनं। दमुनाः इति अस्ति। दमु उपशमे, उपशमार्थे दमु धातु अस्ति उदित, तस्य दम् अवशिष्यते। अन्तर्भावितण्यर्थात् नाम णिच् नास्ति तथापि णिजर्थः अत्र अस्ति, दमयति इति अर्थे। दमेरुनसिः इति वदति। दम् धातोः उनसि प्रत्ययः भवति। उनसि इत्यत्र इकारः इदित् अस्ति इति चिन्तयामि, उनस् इति अवशिष्यते। दम् उनस्, दमुनस्, सम्यक्, दाम्यति, दमुनस्। तर्हि महोदय, सकारान्त पुल्लिङ्गशब्दस्य यथा रूपाणि प्रचलन्ति तद्वत् दमुनाः, दमुनसौ, दमुनसः, दमुनसं, दमुनसौ, दमुनसः, दमुनसा, दमुनसे, दमुनसः, दमुनसः, दमुनसि, एवं इत्यादि रूपाणि अत्र भवन्ति। दीर्घमध्योऽपि अस्ति एषः, नाम मध्ये उकारस्य दीर्घः ऊकारोऽपि अत्र भवति, यथा दमूना, दमुनाः, प्राचीनबर्हिः, शुचिर्बर्हिषौ इति नाम नामनिधानात्, नामनिधानाख्ये ग्रन्थे दमूना दमुनाः इति उभयापि उभयथापि श्रूयते। प्राचीनबर्हिः शुचिबर्हिषौ, प्राचीनबर्ह्यर्थे शुचिबर्हिषौ, शुच्यर्थे यः बर्हिः तदर्थे वा एतद् अस्ति। बर्हिशब्देन अत्र किं विवक्षितमिति द्रष्टव्यम्। नामविधान कस्मिंश्चित् ग्रन्थे, नामनिधानाख्ये ग्रन्थे अथवा किमपि स्यात् यत् ग्रन्थः वा कोशः वा अथवा कुत्र तेम् उद्धरणं दत्तम् अस्ति, तत्र उकारोऽपि अस्ति दीर्घः ऊकारोऽपि अस्ति इति अस्ति। किन्तु प्राचीनबर्हिः इत्यनेन किं विवक्षितम् इत्यपि द्रष्टव्यम्, बर्हिषौ इत्यपि द्रष्टव्यम्। बर्हि इति शब्दः पूर्वमागतः वा? आम् प्रायः न आगतं वा? आं महोदय, गतपाठे प्रथमं शब्दः। अग्निनामसु एव खलु? आम्। हा, तर्हि अग्निनामसु। महोदय, वृद्धिं यः प्राप्नोति खलु। हा, बृंहि धातोः, सत्यं। तर्हि तत्र प्राचीनबर्हिः अर्थात् प्राचीनः यः अग्निः, शुचिबर्हिः नाम शुचिं शुद्धिं करोति यः अग्निः इत्याद्यर्थे अपि एषः शब्दः प्रयुक्तः क्वचिद् इति एतत् श्लोकं दृष्ट्वा भासते। इतोपि प्राचीनबर्हिः कः, शुचिबर्हिः कः, तद्विषये इतोपि अनुसन्धानं करणीयम्। अत्र एतावदेव वक्तुं शक्नोमि। अस्तु, नाम कोशे लिखितस्य दमुना, दमुनाः, दमुनस् इति शब्दस्य दमुनाः इति प्रयोगः तु अस्माभिः चर्चितः एव, सः तु विषयः स्पष्टः स्यादेव इति चिन्तयामि। शुक्रचित्रभानुः एतदस्ति खलु अग्रिमं नाम, एतत् समग्रम् शुक्र एव। अस्ति किल? शुक्र पृथक्तया अस्ति वा महोदय? पश्यामः पश्यामः व्याख्याता किं कथयति। शुक्र अष्टाध्याय्यां तु पृथक्तया लिखितं शुक्र पृथक् अस्ति इति। वा? अस्तु, तर्हि आं, पृथक् पश्यामः अत्र पश्यामः। हा, तथैव भासते शोचयति। तर्हि मया एव मूलश्लोकः सम्यक् न लिखितः, एकवारम् अत्रत्य मूलं पश्यामः।
उपरि गच्छामि। अत्र मूलं कुत्र अस्ति? हा, अत्र पश्यन्तु। हाँ, मया एव तत्र वर्ड् मध्ये सम्यक् न लिखितं। सम्यक् शुक्रश्चित्र अस्ति, न तु शुक्रचित्र अस्ति। सम्यक् करोमि। गृही न न, मया सम्यक् लिखितः खलु, परन्तु अधुना सम्यक् न पठन्नस्मि अहम्। आम् आम् आम्। शुक्रश्चित्रभानुर्विभावसु, त्रीणि नामानि सन्ति अत्र। शुक्रः, चित्रभानुः, विभावसुः। सम्यक्, तर्हि शुक्रः इति पश्यामि। दैत्याणां गुरोः अपि नाम अस्ति, अग्नेः अपि नाम अस्ति। तर्हि पश्यन्तु, उभयत्रापि शुक्रशब्दप्रयोगः दृश्यते, यद्यपि अन्येपि बहवः अर्थाः शुक्रशब्दस्य सन्ति। तर्हि किम् उक्तवान्? शोचयति, ऋज्रेन्द्र इत्यादि इति निपातन नाम इति निपातितः। शुच धातोः रक् प्रत्ययान्तः निपातितः एषः। ऋज्रेन्द्र इत्यादि सूत्रद्वारा रक् प्रत्ययः क्रियते। तर्हि निपातनेनैव शुच एतस्य चकारस्य ककारोऽपि भवति। शुक्र शुक्र, हम्म, शुक्रशब्दः सिद्धः भवति। शोचयति, तर्हि शुच यः धातुः अस्ति सः शुद्ध्यर्थे भवति खलु, अपि च शोकार्थे अपि भवति खलु। पश्यामः एकवारं धातुपाठं पश्यामः। शुच धातोः कति अर्थाः, कतिधः सन्ति? शुच शोकार्थे अपि अस्ति, पूतिभावे। आमाम्, उभयत्। तद् गीतायाम् अस्ति खलु, न त्वं शोचितुमर्हसि, नाम शोकं कर्तुं न शक्नोषि त्वम्। अपि च पूतिभावे नाम पवित्रीकरणार्थे अपि भवति। तर्हि अत्र पवित्रीकरणम् अस्ति, नाम अग्नौ प्रज्वलनं प्राप्य पवित्रं भवति, यथा धातवः, ताम्रः, सुवर्णम् इत्यादिकं सर्वं, तथा अत्रापि अवगन्तव्यम्। अन्यः अपि प्रकारः उक्तः। शुक्रः अर्थात् रेतः, रेतः नाम वीर्यम्। अस्य अस्ति इति वा, एवमपि विग्रहः कृतः अस्ति। तर्हि शुक्रशब्दात् अर्ष आद्यच अच् इति प्रत्ययः मतुबर्थे भवति। शुक्र अ यस्य इति इत्यादिकं कृत्वा तत्र शुक्रः इति शब्दः सिद्धः भवति। कथं? शुक्लवर्णत्वादिति वा, न? शुक्लवर्णः, अग्नेः शुक्लवर्णः अपि भवति वा? मया तु न दृष्टः। अभास्वरशुक्लः अस्ति किल न्यायशास्त्रे तु। अग्निः वा? भास् हा न भास्वरशुक्लः अस्ति, जलस्य अभास्वरशुक्लः अस्ति किल। जलस्य अग्नेः विषये अपि उक्तं वा? हा, भास्वरशुक्लः अस्ति। अग्निः। आम् आम्। ओहो, तथा वा? परन्तु द्रष्टुं तु कदापि साक्षात् कथं नैयायिकाः चर्चनीयाः एकवारं। अस्तु। द्रष्टुं तु कदापि अग्निः श्वेतः न दृश्यते खलु महोदय, तत्र। शुक्र इति ग्रह श्वेतवर्णीयः भवति खलु। अच्छा, सः एव अत्र तस्य वर्णः इति वा? प्रायः तथा विवक्षितं स्यात् वा? परन्तु शुक्रग्रहस्य दोषः भवति चेत् हा, श्वेतवस्त्राणि, श्वेतधान्यं तथा दानं दीयते इत्यादिकमपि अस्ति अत्र उत्तरे अपि अपि। च अपि च डैमण्ड् डैमण्ड् तत्र तदपि शुक्र श्वेतं भवति, आमां। न, शुक्रस्य श्वेतत्वं तु प्रसिद्धमस्ति, परन्तु जातकादौ शुक्रदोषे सति श्वेतवर्णस्य दानं धारणम् इत्यादिकं दक्षिणे अपि अस्ति खलु, तत्रापि भवतामपि अस्ति खलु एतादृशः विचारः? न जानामि। न, विजयाजी यथा उक्तवती खलु। भवती म्यूट् अस्ति वा? न अस्मि, परन्तु अच्छा, एवम् ऊहा कृता, नाम हा, डैमण्ड् इति। ऊहा। तद् डैमण्ड् इति, डैमण्ड् ऊहा कथं कृता? नाम तत्र न तत्र अङ्गुलिषु धारयन्ति। अङ्गुलीषु धारयन्ति खलु, तत्र शुक्रस्य डैमण्ड्। एवमेवम् एवं, तत्तु अत्रापि अस्ति। अङ्गुलिषु धारणं नाम ग्रहाचारवारणाय अङ्गुलिषु रत्नधारणं तु सर्वत्र अस्ति। किन्तु अत्र किं भवति, विशिष्य तत्तद् ग्रहसम्बद्धाः वर्णाः अपि भवन्ति। अतः पुरोहितः तत्तद् ग्रहदोषवारणाय तत्तद् वर्णधान्यं वा वस्त्रं वा तथा दानं कारयति। अस्तु, भवतु, अत्र आगच्छामः। शुक्र इति श्वेतः, रेतः नाम अच्छा, अस्तु अस्तु अस्तु। वर्णः नास्ति तस्य शुक्रः। न न न, अस्ति अस्ति,
अस्ति, तदेव नैयायिकाः तथा वदन्ति खलु। शुक्रः रेतः अस्य अस्ति, नाम वीर्यम् अस्य अस्ति, अस्तु। तच्च अत्र वर्णत्वेन गृहीतं, शुक्लवर्णत्वादिति। तर्हि अस्तु, नाम महोदय मूलतः तस्य महोदय उत्पत्तिसमये। अग्रे अग्रे लिखिता महोदय रलयोर् एकत्वम् इत्युक्ते लकारस्य स्थाने रेफं कृत्वा। हाँ, शुक्ल शुक्र तद् न स विषयः सः एव अस्ति, परन्तु शुक्लत्वे, हाँ, यदा सः आदौ उत्पद्यते, कः तेजः अग्निः, तदा शुक्लः एव भवति इति वक्तुं शक्यते, परन्तु व्यवहारे तथा मया तु अद्यावधि न दृष्टम्। एक चिंगारी होती है ना, स्फुलिंगम, ये पत्थर के साथ पत्थर टकराएगा, लोहे के साथ लोहा टकराएगा, लौहेन यदा लौहः घर्षितः भवति तदा यत् स्फुलिंगम् उत्पद्यते, चिंगारी, हिन्द्याम् अथवा उर्दू मध्ये चिंगारी इति वदन्ति, तस्य वर्णः कदापि श्वेतः न दृष्टः। चुल्लिकायाम् अग्निः ज्वलिति तत्रापि रक्तिमा भवति, तत्र रक्तत्वं लोहितत्वम् एवं भवति। अतः अस्तु, अत्र मम मम संशयः, अज्ञानं मम, एतत् नैयायिकैः सह चर्चां कुर्मः भवन्तः अपि। भवतः पार्श्वे वाणी महोदय। अस्तु अस्तु अस्तु, मान्यः। न, भवन्तोऽपि अधीयते, अतः भवन्तः। भास्वरशुक्लरूपम् इति पठितवन्तः। जलस्य हाँ, अभास्वरशुक्लरूपम् इति अस्ति इति हाँ, अग्नेः जानामि। कथमिति पृच्छामः, दर्शयन्तु इति वदिष्यामि अस्तु। वदिष्यामि। अस्तु मान्यः। पवित्रं नय्य करोति इति शुक्लवर्णः वा? किं करोति? पवित्रं, शुचि। न न, तत्तु, परन्तु तत्तु तस्य धर्मः स्यात्, नाम पवित्रं तदेव। करोति, तस्य वर्णः न स्यात्, तर्हि वर्णः न स्यात् इति। अपि च अथवा एवं वा स्यात् यत् यत् पदार्थं ज्वालयति, यं पदार्थम् अग्निः ज्वालयति, तस्य ज्वालनकारणात् तत्र रक्तिमा आयाति, अथवा पीतत्वम् आयाति, अथवा लोहितत्वम् आयाति। मूलतः तु तत्र श्वेतत्वमेव इति तत्र अहं किञ्चित् किञ्चित् अवगच्छन् अस्मि। अस्तु, चर्चां कुर्मः एकवारं नैयायिकैः सह अपि, यत् अग्निः श्वेतः कथं, यतः तत्र तु प्रत्यक्षादिप्रमाणैः सर्वं साध्यते, अतः एतदपि साधयेयुः कदाचित्। अस्तु। हाँ, परन्तु एकत्र मया अग्निः श्वेतः दृष्टः, अधुना स्मरामि। विद्युत् निर्मीयते खलु, उपरिष्टात् यदा जलं पतति, अत्र आम् आम्। एतद् इलेक्ट्रिसिटि प्रोजेक्ट्स् भवन्ति खलु, यथा अस्माकं हिमाचले तु बहु अस्ति, प्रायः हिमाचले निर्मिता विद्युत् मध्यभारतं यावत् भारतस्य पोषणं करोति, तथा हिमाचले विद्युतः निर्माणं भवति। अत्र भाखड़ा प्रोजेक्ट् इत्यादिकं, व्यास् प्रोजेक्ट्, सतलुज् प्रोजेक्ट् इति एवम् अस्ति। तत्र अहं कदाचित् दृष्टवान्, यदा बहोः उन्नतात् जलम् अधः पात्यते, उन्नतात् स्थानात्, तदा अधः तस्मात् जलात् तत्र वेव्स अथवा अग्निः उत्पद्यते। तत्र वहां की चिंगारियों में सफेद रंग होता है, तत्र श्वेतत्वम् अस्ति, तत्र पीतत्वं लोहितत्वं न भवति। ततः यन्त्राणि भवन्ति, तानि यन्त्राणि ताः तरङ्गाः सङ्कलय्य अग्रे विद्युतं प्रेषयति। तत्र किञ्चित् कदाचित् दृष्टवान् इति स्मरामि, परन्तु हा, अस्तु, जलात् तेजसः उत्पत्तिः इति यदा उच्यते, तस्मिन् क्रमे एवं श्वेतत्वं तैः उच्यमानं स्यात्। अन्यत्र तु पीतत्वं तत्तद् पदार्थसंयोगेन आगच्छति वा इति मम बुद्धिः सद्यः वदति। इतोपि नैयायिकैः सह चर्चां करिष्यामः। अस्तु, ते पदार्थज्ञाः, अस्तु, वयं तु शब्दज्ञाः। यद्यपि पदस्य अर्थः, शब्दः यदि ज्ञातः शब्दार्थोऽपि ज्ञातः भवति, परन्तु एतादृशेषु विषयेषु अस्माकं न्यायशास्त्रं सहकरोति, तत्र स्पष्टता लभ्यते। भवतु। हाँ, शुक्रः स्याद्भार्गवे ज्येष्ठमासे वैश्वानरे पुमान्। शुक्रः स्यात्, शुक्रशब्दः भार्गवार्थे, ज्येष्ठमासार्थे, वैश्वानरार्थे पुल्लिङ्गे भवति। रेतः वीर्यार्थे अपि अस्ति, अक्ष्यर्थे अपि अस्ति, उग्भि, उग्भदोः, अक्षिरुग्भिदोः, उग्भिद्, एतत् किं स्यात् एतद् द्रष्टव्यम्।
न न, ऋग्भिद्, पक्षी ऋग्भिद्। रुजं भिनत्ति इति ऋग्भित्। एषु अर्थेषु एष क्लीबे अस्ति, नाम नपुंसकलिङ्गे अस्ति। तर्हि सूर्यः कुत्र आगतः अस्मिन् प्रक्षिप्तश्लोके? भार्गवः सूर्यः भवति वा? ज्येष्ठमास भार्गवः तु सूर्यः एव नास्ति महोदय। सूर्यः नास्ति वा? अन्यः अर्थः सूर्यः अस्ति अस्ति महोदय। अस्ति खलु? भार्गवः अस्तु, तर्हि सम्यक्, नाम एते पर्यायशब्दाः भवन्ति इति। एषु एषु अर्थेषु च अस्य एषः एतदेतत् लिङ्गं भवति इत्येव अत्र विवक्षितम् अस्ति तावदेव। अस्तु, शुक्रः। अग्रिमः शब्दः चित्रभानुः खलु? शुक्रश्चित्रभानुः। चित्राः नाम चित्रविचित्राः, विभिन्नवर्णीयाः। भानवः यस्य अस्य है। हाँ, अस्तु अस्तु। भानवः, भानुः नाम सूर्यः खलु? भानु। अतः अस्य चित्राः भानवः सन्ति, तदेव अस्मिन् पृथ्वीलोके यत्र वयं भवामः अस्माकं कृते तु एकः एव सूर्यः दृश्यते। वस्तुतः तथा नास्ति। वेदे अपि अस्ति एषः विषयः। अनन्ताः आकाशगङ्गाः उपरि वर्तन्ते, अनन्तानि ब्रह्माण्डानि सन्ति। ब्रह्माण्डं यदि एकपदेन वदामः तर्हि तु अनन्तम् अस्ति इत्येव वदामः, परन्तु तत्रापि अस्माकं यावत् पर्यन्तं गन्तुं द्रष्टुं वा परिधिः सामर्थ्यं वा अस्ति मानवानां, ते गच्छन्ति, चन्द्रमसं गच्छन्ति, ततोपि किञ्चित् वा ऊर्ध्वं गच्छन्ति, परन्तु ततः अग्रे किम् इति प्रश्नः भवति। अथ आनन्त्यम् अस्ति। अतः चित्राः द्वादश आदित्याः तु वेदे अपि उच्यन्ते। अतः चित्राः भानवः अस्य वर्तन्ते। चित्राः नाम विचित्राः अथवा बहुवर्णयुक्ताः भानवः नाम यत्र कुत्रापि सूर्यः वर्तते तत्र अग्निः अस्ति खलु। अतः अग्नेः एते भानवः नाम सूर्याः वर्तन्ते इति भावः स्यात् इति अहम् ऊहे। णत्वं न भवति अत्र इति उच्यते क्षुब्नादिषु च। चित्रभानुः इति संज्ञा अस्ति, अतः पूर्वपदार्थसंज्ञायामगः इत्यनेन णत्वं स्यात्, यथा शूर्पणखा इत्यादिषु। तर्हि अत्र चित्रभाणुः इति स्यात्, परन्तु क्षुब्नादौ पाठत्वात् णत्वं न भवति इति भावः। क्षुब्नादिषु तादृशाः शब्दाः पठ्यन्ते यत्र णत्वसम्भावना भवति, परन्तु णत्वं न भवति, णत्वं वार्यते इति तत्र उच्यते। चित्रभानुः पुमान् वैश्वानरे। वैश्वानरः नाम अग्निः। तदर्थे पुंलिङ्गे चित्रभानु शब्दः भवति। वैश्वानरे च अहस्करेऽपि च। अहस्करः कः? सूर्यः एव खलु। वैश्वानरः अग्नेः अर्थे भवति। अहस्करः नाम दिवाकरः। अहः करोति इति अहस्करः, तस्मिन् अर्थे अपि भवति, पुल्लिङ्गे एव भवति इति भावः। अहः करोति इत्युक्ते किम् अस्ति महोदय? अहः नाम दिनम्, अहनि, अहन्। अस्तु अस्तु। द्वितीया एकवचनम् इति इति अस्ति। ततः अग्रिमं किमस्ति? विभावसुः। चित्रभानुर्विभावसु। विभावसु इति नाम अस्ति खलु। विभा अर्थात् प्रभा, वसु अर्थात् धनम् अस्ति यस्य, बहुव्रीहिः अस्ति, नाम प्रकाशः सर्वत्र क्रियते अग्निन्, अतः विभावसुः एषः भवति। विभावसुस्तु भास्करे, नाम विभावसु शब्दः भास्करे भवति। हुताशने, हुताशनाख्ये अग्नौ, हारभेदे चन्द्रे, हारभेदः अपि कश्चन अस्ति। कण्ठे हारः ध्रियते खलु, तस्मिन् अर्थे अपि अस्ति। चन्द्रे, चन्द्रमसोऽप्यर्थे विभावसु शब्दः अस्ति इति भावः। ततः महोदय चन्द्रे इति को अर्थः? चन्द्रमा, चन्द्रमाः। चन्द्रशब्दः अकारान्तोऽपि अस्ति, सकारान्तोऽपि। सकारान्तः चन्द्रमस् शब्दः। चन्द्रशब्द अकारान्तो, चन्द्रः चन्द्रौ चन्द्राः, चन्द्रमाः चन्द्रमसौ चन्द्रमसः, उभयथापि शब्दाः सन्ति, शब्दौ स्तः। अच्छा जी, अग्रिमं किमस्ति? शुचिः इति अस्ति महोदय। केवलं शुचिः। शुचिः अपि अन्यः शब्दः अपि अस्ति, अपित्त। एकक्षणम्। तत्तु भिन्नं महोदय। शुचिः शुचि इति अपित्तम्। अग्रिमः शब्दः तर्हि केवलं शुचिः इत्येव खलु। शुचिं पवित्रं करोति, शुचयति। शुचि इति शब्दात् तत् करोति, तदा चष्टे इत्यनेन सूत्रेण शब्दादपि णिच् प्रत्ययः भवति।
कस्मिन् अर्थे तत् करोति तदा चष्टे कस्माचिदपि शब्दात् भवति नामधातुः सम्पाद्यते एतेन नामधातुः भवति चुरादिगणीयं सूत्रं नैव भुवादिगणीयम् एतद् गणसूत्रं वार्तिकत्वेनापि पठ्यते तत् करोति तदा चष्टे तर्हि तत् करोति शुचिं करोति कः अग्निः इत्यर्थे शुचि इति शब्दात् अणिच् भवति तत् करोति तदा चष्टे इति वार्तिकेन तस्य इ अवशिष्यते शुचि इ अग्रे किं वदति अच इः अच इः हा णिजन्तात् इ प्रत्ययः शुचि इ पश्यन्तु णिजन्तः धातुः कः जातः शुचि इ सम्यक् शुचि ईच हा। इदानीं धातोः कृत् प्रत्ययः क्रियते सः कः औणादिकः इ किं जातं शुचि इ ततः णेर् णिट् इत्यनेन णिचः लोपः भवति एवं खलु का स्थितिः लब्धा शुचि इ तर्हि शुचि इत्यस्य इकारः कुत्र गच्छेत् एषः प्रश्नः अस्ति अत्र शुचि इत्यत्र तु स्वभावतः एव एकः इकारः अस्ति खलु तस्मात् तत् करोति इत्यनेन णिच् कृतः णिजन्तात् वदति अचः इः इत्यनेन इ प्रत्ययः भवति तर्हि स्थितिः जाता शुचि इ इ मध्यम मध्यस्थः इ अस्ति णिच् तस्य अस्तु णेर् णिट् इत्यनेन लोपं कुर्मः अनिडादौ आर्धातुके परतः णेर्लोपः स्यात् तर्हि स्थितिः जाता शुचि इ इति जाते शुचि इत्यस्य इकारः कथं लुप्येत महोदय, अत्र महोदय एवं भवति इति मन्ये महोदय। आदौ यः शुचि इति मूल शब्द अस्ति महोदय, हम्म तत्र अयं तु महोदय कश्चन प्रातिपदिकरूपेण तत् महोदय तत् करोति तद् अचष्टे इति गणसूत्रेण हम्म तत्र निच् प्रत्यय हम्म कृतः। हम्म अत्र महोदय टेः इति सूत्रेण लोपं भवति महोदय। हम्म ते अतः शुचि इति एव तिष्ठति महोदय। इष्ठि में न टेः सूत्रद्वयम् अस्ति आमाम् इष्टवान्। न न एक महोदय, यः अग्रिमं सूत्रमस्ति महोदय, तत्र सिक्स् फोर् गत्वा वन् फैव् सिक्स् उभय फोर् वन् फिफ्टि सिक्स् इति तत्र सूत्रमस्ति महोदय। इष्ठे में यस्सु एवं निमित्तानि भवन्ति एकक्षणम् इष्ठन् इयसुन् सिक्स् फोर् वन् फिफ्टि इम्निच् सिक्स् अस्ति इति इष्ठन् मन्ये। इयसुन् इम्निच् आ, इत्यादिषु आ, प्रत्ययेषु परतः इति अहं इष्टवान् परम्। स्मरामि एतद् खलु एतदेव अच्छा हाँ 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 अत्र। वार्तिकमस्ति अत्र अत्र णौ इष्ठवत् प्रातिपदिकस्य कार्यं भवति इति वक्तव्यम् आम् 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 अरे सम्यक् भवान् तु सम्यक् जानाति उत्तमं तर्हि महोदय। नाम णिचि परतः एतत् बुद्धौ विचारः आसीत् परन्तु मम न स्फुर्यमाणमासीत् णौ नाम णिचि परतः इष्ठवत् प्रातिपदिकस्य इष्ठवत् भावः भवति हा यद्यपि टेः इति सूत्राय यद्यत् परतः अपेक्षितं तेषु अत्र कोऽपि नास्ति कुत्र अस्माकं प्रसङ्गे कुत्र शुचि इ इत्यादिषु प्रसङ्गे परन्तु नाम एतस्य कृते के अपेक्षिताः परतः इष्ठन् वा भवेत् इयसुन् वा भवेत् अथवा इमनिच् वा भवेत् तेषु तु एकोऽपि नास्ति अत्र तर्हि तत्र प्रातिपदिकेन किं क्रियते णौ परतः यत् प्रातिपदिकं भवति णिचि परतः यत् प्रातिपदिकं भवति णिचि परतः अस्माकं प्रातिपदिकम् अस्ति शुचि णौ इष्ठवत् नाम इष्ठन् प्रत्यय परतः यत् कार्यं भवति तत् कार्यं भवति इति वक्तव्यम् तर्हि इष्ठन् प्रत्यय परतः किं भवति टेः इत्यनेन सूत्रेण लोपः भवति सम्यक् भवता सम्यक् उक्तम् अतः अत्रत्यं विचारम् अवगन्तुं भवद्भिः टेः इति सूत्रं पूर्णतया अवगन्तव्यं भविष्यति एतत् वार्तिकमपि अवगतं भविष्यति ततः अत्र लोपः भविष्यति सम्यक् उत्तमम् धन्यवादः महोदय तर्हि शुचि इत्यत्र इकारस्य लोपः जातः टेः इत्यनेन तर्हि शुचि विभक्तिकार्ये कृते शुचिः इति रूपं सिद्धम् अत्र भवति अन्यः अपि प्रकारः उक्तः यद्वा शोचति नाम अथवा शोकं करोति
न न शोकं करोति इति वा अतः शुद्धिं करोति इति वा। अत्रापि महोदय अन्तर्भावित। हाँ अन्तर्भावितन्यर्थः तु अस्ति शुचेः शोचयति। हाँ शोचति इत्यत्र तु शोकार्थः खलु धातोः। तर्हि शोकार्थः कथं गम्यते नाम ज्वालयति अतः शोकः जायते इति वा। यदा ज्वलनं भवति तदा शोकः जायते एव खलु शरीरस्य वा किमपि यतः तत्र यदि शोचति इति ते किम् अस्ति तत्र तु शुद्धीकरोति इत्येव अर्थः अस्ति किल न एवं वा महोदय? तद् एकवारं धातुद्वयमपि कुत्र कुत्र वर्तते इति पश्यामः। शुच् स्वसङ्गणके आगतं शोके भुवादिः शोचति शोचतः शोचन्ति अत्र रूपाणि भविष्यन्ति। दिवादौ तु शोच्यति इति खलु शुच्यति दिवादौ तु शुच्यति इति अस्ति। तर्हि शोचति इति अस्ति तर्हि शोकं करोति इत्यर्थः एवं खलु। तर्हि निजर्थः चेत् तर्हि शोकः कथं कार्यते शोकः नाम तदेव ज्वलनादिना इति वा स्यात् अर्थः इतोपि अत्र अर्थानुसन्धानं करणीयम्। व्युत्पत्तेः तु स्पष्टता अस्ति एव खलु अन्तर्भाववितरणे अर्थात् शुचेः इगुपदज्ञा व्रीगिरहकः इत्यनेन शु शुचिं पवित्रं करोति यद्वा शोचति इति उक्तम् इत्युक्ते पवित्रार्थे उक्तं वा शोचति इति? न न न न अत्र पश्यतु व्याख्यायां मान्यः शोचति तर्हि शोचति इति क्रियापदं कुत्र भवति भुवादिगणे भवति दिवादिगणे न भवति भवति भुवादिगणे कः अर्थः उक्तः शोकार्थः सत्यं सत्यम् अथवा धातूनाम् अनेकार्थत्वं स्वीकरणीयं यदि शोकार्थः अत्र न अपेक्षितः इति वा अत्र कथञ्चित् निर्वाहः। महोदय तत्र अन्तर्भावत वित नाम णिच् न दृश्यते परन्तु णिजर्थः तत्र धातोः अन्तः भवति। हा तत् शब्दस्य अन्तर्भाव भावित त इति किमर्थम् अस्ति तत्र? अन्तः भाव्यते इति अन्तर्भावितः कः ओ णिच् विस्तर्भावितः णिजन्तात् ण्यन्तार्थ शुचेः णिजन्तात् क्तप् प्रत्ययान्तमस्ति तत् अस्तु अस्तु हम्म, अस्तु तथा अस्ति। महोदय यदि अत्र अन्तर्भावित न्यर्थ अस्ति तर्हि महोदय विग्रहवाक्यं शोचयति इति न पुनः न न भवितुमर्हति। न न न न क्रियापदं द्रष्टुं तथैव भवति परन्तु णिज् णिजर्थः एव केवलं तत्र भवति णिच् न दृश्यते न श्रूयते अन्तर्भावितर्ण्यर्थे अयमेव विशेषः। अस्तु इत्युक्ते महोदय विग्रहवाक्ये निच् प्रत्ययं कृत्वा न श्रूयते। णिच् प्रत्ययः न श्रूयते यदि श्रूयेत न श्रूयते। तर्हि अन्तर्भावित इति वक्तव्यस्य अपेक्षा एव नास्ति णिच् तात् साक्षात् तत्र भविष्यति एवं खलु अस्तु सम्यक् अस्तु अस्तु ततः इगुपदहात् इत्यादि उणादिसूत्रेण इन् प्रत्ययः भवति बस् शुचि शुचि विभक्तिकार्यं कुर्मः शुचिः सम्पन्नम् शुचिः ग्रीष्माग्निशृङ्गारेषु नाम ग्रीष्मार्थे अग्न्यर्थे शृङ्गारार्थे आषाढे शुद्धमन्त्रिणि आषाढ अषाढे अषाढे अषाढार्थे शुद्धमन्त्रिणि शुद्धमन्त्रणां करोति यः सः तादृशशुद्धमन्त्रणार्थे मन्त्रिण्यर्थे अपि भवति ज्येष्ठे च पुंसि अपि च ज्येष्ठमासे अपि अथवा ज्येष्ठार्थे च पुल्लिङ्गे भवति नाम एते ये अर्थाः उक्ताः प्रथमपङ्क्तौ ते पुल्लिङ्गे सन्ति शुद्धमन्त्री कः इति द्रष्टव्यम् धवले नाम श्वेतार्थे शुद्धे शुद्धार्थे अनुपहते उपहतः न उपहत अनुपहतः अनुपहतार्थे अपि भवति परन्तु त्रिषु लिङ्गेषु नाम शुद्धे अनुपहतार्थे च त्रिषु लिङ्गेषु भवति उपहतः अनुपहतः कः एतदर्थं कोशान्तरं द्रष्टव्यम् अथवा अग्रे कदाचित् आगच्छेत्। हाँ जी अग्रिमः शब्दः तावदेव अप्युपित् किल बाणव
बाणवा बाणवो न न न, ततः पूर्वमेकमस्ति खलु। अपित् किमस्ति तत् न अवगतं महोदय, तत् अपपित् अप् अप् अपपित् अप्पित्तम् अपपित्त। अप्पित्तम् हा, अपपित्त। अप्पित्तम् अप् प्लस् पित्तम् अप्पित्तम्। पश्यामः किं वदति। अपाम् अपशब्दः नित्यबहुवचनान्तः खलु, उपकारान्तः जलार्थे। अपां नाम जलानाम् अथवा न जलस्। पित्तम् इत्यपि भवितुमर्हति वा? न न, तर्हि द्वितीयः पकारः न आगमिष्यति, तथा चेत् अपित्तम् इति भविष्यति, एवम्। अपित्तम् इति न भविष्यति। अस्तु अस्तु। हम्म। तर्हि अपां पित्तमिव। ओहो, तथा वा? नाम जलस्य पित्तमिव भवति, यथा शरीरे अस्माकं पित्तम् अस्ति खलु। वायुपित्तम् एतत् सर्वम् आ, आयुर्वेदे। पित्तदोषविशेषः भवति खलु शरीरे एकः। हम्म। आङ्ग्ले अपि वदन्ति खलु पित्तं, किं वदन्ति आङ्ग्ले? रिटमेलिजं कटमेलिजं किमपि एवं स्मरामि। वात पित्त कफ किं किमपि भवति। अस्तु, पश्यन्तु भवन्तः। अपां पित्तमेव, नाम अपाम् एतत् पित्तमेव भवति। अपः आपः याः सन्ति तासां पित्तमेव भवति तत्। पित्तं शरीरे कदाचित् साक्षात् दृश्यते अपि, कदाचित् न दृश्यते, अन्तः अनुभूयते। नाम रक्तसम्बन्धिनी काचित् प्रक्रिया, किञ्चन परिवर्तनशीला प्रक्रिया, अथवा शरीरस्य सञ्चालनाय एका आवश्यकता अस्ति। तत्र आयुर्वेदे चरके स्वस्थलक्षणे उच्यते समदोषाः समाग्निश्च समधातुमलक्रियः प्रसन्नात्मेन्द्रियमनः स्वस्थ इत्यभिधीयते। नाम स्वस्थः कः अस्ति इति स्वस्थलक्षणमुच्यते। तत्र सर्वादौ एव उच्यते समदोषाः, नाम न वातदोषः पित्तदोषः कफदोषः, नाम कफाः एते समत्वे अपेक्षिताः, बैलेन्स् लेवल् मध्ये अपेक्षिताः शरीरे, सः स्वस्थः भवति। तेषु पित्तम् अपि एकम् अस्ति। हा, नाम रक्ताणूनां कश्चन गुणविशेषः, विशेषेण तु भवत्सु नाम भवन्तः जानीयुः अथवा वैद्याः ये सन्ति ते जानीयुः। अस्माकं वंशी महोदया तु तत्र आयुर्वेद क्षन्तव्यः, होमियोपैथी तज्ञ अपि च योगतज्ञ, योगविज्ञानतज्ञा अपि अस्ति। अतः पित्तविषये किञ्चित् वदति वा महोदय? पित्तं नाम शरीरे किं भवति, क्या है उसका स्वरूप, क्या है, क्या वो रक्त से विशेष संबंधित है अथवा किम् अस्ति तत्? कफः तु दृश्यते, ज्ञायते, वायुः अपि ज्ञायते, पित्त का हम क्या रूप ले सकते हैं, कथम? एक अहं तु एवं जानामि, कदाचित् औष्ण्यं भवति खलु अन्तः, तदा वदन्ति नाम अस्य किमपि जीर्णं न जायते एव पित्तं। अस्ति महोदय, पित्तं। पित्तं तु तत्र उष्णशक्तिः यत् अस्ति तदेव अस्ति तत्र उष्णशक्तिविशेषः एव पित्तं। पित्तं खलु। हा, आम् आम्, पित्तम् इति वदति। अतः तत्र अपां पित्तम् इव इति उक्तं, हा, यतोहि अग्नितः एव अग्नेः जलं भवति किल तत्र। हा, यदि प्रकृतिः किं तत्र आकाशात् वायुः, वायोः अग्नि, अग्नेः आपः इति वदामः किल। हम्म, तत्र अग्नेः आपः भवति तत्र, अतः तत्र अपाम्, अपाम् अपां पित्तः अस्ति वा अग्निः हम्म, इति वक्तुं शक्नुमः वा इति। भवितुमर्हति। एक अन्यदपि चिन्तयामि, यथा नाम जलं यदा अग्निसंयोगं प्राप्नोति तदा यथा अस्माकं मानवानां शरीरे पित्ताधिक्यं जायते, तर्हि शरीरे लघु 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 नाम दाने, जिसे हिंदी में बोलते छोटे छोटे दाने से बन जाएंगे पूरे शरीर, अर्थात शरीरस्य किञ्चित् अन्तः ज्ञायते, नाम अस्य पित्तम् अस्ति, तस्य त्वचं दृष्ट्वा एव जानीमः वयं, नेत्रं दृष्ट्वा एव ज्ञायते पित्तम् अस्ति अस्मिन् इति। तद्वत् जलं यदा अग्निसंयोगं प्राप्नोति तर्हि तत्रापि विभिन्नानि परिवर्तनानि अन्तः दृश्यन्ते। इदं तु न दृश्यते परन्तु अनुभूयते। केचन वदन्ति मम शरीरम् उष्णशरीरमस्ति, तत्र हाँ, उष्णशरीरमस्ति इति। केषाञ्चन दृश्यते अपि, केषाञ्चन नापि हा, दृश्यते। न दृश्यते। उभयथा अपि अस्ति। स्वाभाविकेन पित्तदोषः अस्ति अधिकम् इति वदामः तत्र। हम्म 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 हम्म। अतः तथा वा स्यात् इति। अथवा यतः जलस्य तु स्वभावतः एव शीतगुणः उच्यते। शीतस्पर्शवत्य आपः इति नैयायिकाः। तथापि उत्पत्तिसन्दर्भे पश्यामः तर्हि तु अस्तु, अग्नेः आपः उत्पन्नाः इति। अस्तु, अन्यत् इतोपि अत्र अग्रे उक्तमपि दाहकत्वात्, नाम अग्निः दाहकः भवति, अतः अपामपि दहनम् अथवा अप्सु अपि अस्य अप्सु पित्तम् इव, साक्षात् पित्तम् इत्यपि न, पित्तम् इव दृश्यते। नाम तर्हि
अन्ततः एतदेव अत्र स्वीकरणीयमिति चिन्तयामि। यदा अग्निसंयोगम् आपः प्राप्नुवन्ति, जलं प्राप्नोति, तदा तत्र पित्तमिव जलामपि सा जलस्य अपि सा प्रकृतिः जायते, यथा शरीरादिषु पित्तस्य प्रकृतिः जायते इति। सम्यक्। महोदय अत्र कश्चन समासः वर्तते। आम्, षष्ठी अपाम् तत्पुरुषः। षष्ठी अपाम् तत्पुरुषः। एव एव इत्युक्ते महोदय अत्र उपमा उपमानम् आमाम् अस्ति। आम् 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 तथा उपमाधर्मः अस्ति कश्चन। समन्वये महोदय अस्ति वा इवा यथा इति? महोदय यथा महोदय पुरुष व्याघ्र एव तद्वदत्रापि भवति। न, तत्र तु षष्ठी न श्रूयते खलु, अत्र तु षष्ठी अस्ति। हि समासः कः महोदय? तत्र तु एकार्थी, तत्र तु समानाधिकरणं नास्ति किल, तत्पुरुषसमासः अस्ति वा? किमस्ति? षष्ठी तत्पुरुषः। इव इति शब्देन तत्र कर्मधारयः एव बुध्यते किल? न न, कर्मधारये तु पूर्वोत्तरपदयोः एतदपेक्षितं खलु। किम्? एकाधिक एकविभक्तिकत्वं वा? आम् आम् आम्। तत्र तु एकविभक्तिकत्वं नास्ति किल? नास्ति, तथा यदि अस्ति तर्हि अन्यत्र गन्तव्यं, मयूरव्यंजकादि। अस्तु। जो समास कैसे भी सिद्ध ना हो, चलो ठोक दो उसको, मयूरव्यंजकादि गण में रख दो। शतकोटि दरिद्राणाम् अनंत कोटि उपायाः, तथा चिन्तनीयम्। इव इति तदेव। अथवा कदाचित् समासेषु लाक्षणिकाः प्रयोगाः भवन्ति। अपां पित्तम् इत्येव वदामः, इवार्थः लक्षणया तत्र आयाति। यतः साक्षात् अग्निः पित्तं न भवति, परन्तु पित्तम् इव अस्ति। पित्तस्य मुख्यार्थः तु भिन्नः एव, मुख्यार्थबाधः अत्र कृतः, पित्तम् इव अस्ति। उपमानोपमेय साम्ये विशेषणविधानं समासे षष्ठ्यन्तं प्रयुज्य दृश्यते वा? अहं न स्मरामि, भवन्तः स्मरेयुः चेत् सूचयन्तु। यथा उपमानानि सामान्यवचनैः इत्यस्ति, तत्र कथं? तत्रापि प्रथमान्तं पदं समासस्य प्रथमं पदं प्रथमान्तं श्रूयते खलु, घनैव श्यामः घनश्यामः इति। उभनु व्याघ्रादिभिः सामान्य प्रयोगदर्सामान्यस्य अप्रयोगः स्यात् सामान्यधर्मस्य। तर्हि व्याघ्रः पुरुष इव, व्याघ्रपुरुषः अन्यत्र इमं पुरस्कृत्य। महोदय, तत्र अपाम् इत्यस्य उपरि संख्या अस्ति खलु? न न, अधः तत् फुट्नोट् अधः च तत्र किमपि हा, दत्तमस्ति वा? अप्सरा इति दत्तमस्ति। एकक्षणम्, एकमस्ति खलु, बाहुलकात् क्वचित् अलुगपि। अस्तु, सौङ्घ्रिपांसैरपां पित्तम् उन्नानशौरिण इति प्रयोगादित्यमुक्तः। तत् एकम् इति फुट्नोट् 1 अस्ति खलु, तत्र 1 अस्ति, तर्हि अस्माभिः फुट्नोट् नम्बर् 1 एव द्रष्टव्यम्, अत्र तेनैव सह सम्बन्धः अस्ति। बाहुलकात् क्वचित् अलुगपि नाम अपां पित्तम्, एवं रीत्या षष्ठ्यः अलुगपि भवति इति भावः। तदेव सो अङ्घ्रिपांसैरपां पित्तम्, अत्र वस्तुतः अलुक् अस्ति। इन्धानः शर्वरिन्नयेत् इति प्रयोगस्य मुकुटः इति मुकुटाचार्यः वदति। नास्ति, तत्र अस्माकं शङ्का नास्ति, तत्र समासविचारः नास्ति, अतः एव द्विधा वदामि अत्र। किम्? अपां पित्तम् इति षष्ठीसमासः एव भवतु, इवार्थः अत्र लाक्षणिकः इत्येकम्। तथापि नहीं जी नहीं, विग्रह में इव तो चाहिए, वो तो जरूरी है। तर्हि कथं समासः? तर्हि मयूरव्यंजकादिः, तावदेव। सद्य एतद् भवतु, भवतां दृष्टौ कश्चन अन्यः समासः यदि आयाति विशेषेण, तर्हि मामपि स्मारयन्तु। सम्यक्। और्वस्तु बाडवो बडवानलः। अग्नेः चतुस्त्रिंशत् नामानि सम्पन्नानि। इदानीं तत्र त्रीणि नामानि बाडवाग्नेः सन्ति, बडवाग्नलस्य वर्तन्ते। और्वः, उर्वस्य मुनेः अपत्यं, नाम अग्नेः भेदः एव एषः कश्चन, कः? बडवानलः। उर्वस्य मुनेः अपत्यम्, उर्वशब्दात् तस्यापत्यमित्यनेन अण् भवति, आदिवृद्ध्यादिकं कृत्वा और्वः इति रूपं सिद्धं भवति इत्यस्ति। अडवानलः इत्युक्ते अग्निः एव अस्ति न किल महोदय? अग्निरेव इति वा? बाडवाग्निः कश्चन भिन्नः कल्प्यते, अग्नेः एव तत् भेदविशेषः इति।
बाणवाग्निः तु तत्र फारेस्ट् मध्ये तत्र भवति वा इति चिन्तयामि। आम् तत्र बाणवानलः अपि तदेव अस्ति वा? तदेव स्यात्। इदानीम् अस्य नामानि दृष्ट्वा ज्ञायते, अग्रे पश्यामः व्युत्पत्तिम्। बाडव बाडव, अस्तु पश्यामः एकवारं किं किं कथयति एषः। ज्ञायते बाडवाग्निः कः। यत्तु बिदाद्यं बहुत्वं स्थितिलोकी उर्वः इति मुकुटतन्न। अस्तु, खंडन में हम नहीं पढ़ेंगे, आगे चलो। तो अग्रे बडवायां भवः, द्वितीयं नाम किम् अस्ति? बाडवा, बाडवः। परंतु ये बड़वा शब्द नहीं हमें मिल रहा है। बड़वा, बड़वा तो उसके उसको भी बोलते हैं, घोड़ी को, खच्चर को भी। पश्यामः बड़वा शब्देन किं विवक्षितमत्र। बडवायां भवः, तत्र भव इत्येण। अत्र अस्ति, पश्यन्तु। बाडवं करणे, न एतत् बाडवशब्दस्य विषये उक्तं। स्त्रीणां, पश्यन्तु मया सम्यक् एव उक्तं, घोडी अथवा घोडा। बाडवं करणे स्त्रीणां, करणे स्त्रीणाम् एवम् अन्वयः स्यात् वा? घोटकौघे, घोटकार्धे, घोटकौघे नाम घोटकानाम् ओघार्थे, समूहार्थे, घोड़ों के समूह में तो ये नपुंसकलिंग में है। पातालार्थे अपि अस्ति। पाताले न स्त्रियां, पाताले स्त्रियां नास्ति। पुंसि ब्राह्मणे, ब्राह्मणार्थे अपि बाडव शब्दः प्रयुज्यते। बडवानले, बडवानले अपि एतत् प्रयुज्यते। परन्तु अन्ततः बडवा शब्दस्य कः अर्थः इति न ज्ञायते। एकवारं कोशम् अन्यत् कल्पद्रुमादिवाचस्पत्यादिकं पश्यामि। एकक्षणम्, अत्र कोशान्वेषणमस्ति खलु। बडवा, प्रसिद्धः अर्थः तु मया ज्ञातः। बडवा नाम अश्वस्य तत्र पूर्ववदश्ववडवौ इति पाणिनेः सूत्रमपि अस्ति। अश्वस्य, स्त्री अश्वः यः भवति, या भवति, तस्याः कृते अपि तथा उच्यते बडवा इति। परन्तु सः तु अत्र अर्थः न इति तु स्पष्टं। परन्तु एकवारम् अमरकोशे किं पृथक्तया बडवा शब्दः अस्ति वा इति पश्यामः। नास्ति, अतः कल्पद्रुमस्य उद्धरणमादौ ददाति। घोटकी, यस् अमरेपि अस्ति एतत्तु, इत्यमरः। अच्छा, अस्ति कुत्रचित्। घोटकी नाम तदेव, स्त्री अश्वः, घोड़ी जिसे बोलते हैं हिंदी में। घोटकी यथा महाभारते। अस्तु, एतत् सर्वं जनार्दनः। अन्येपि अर्थाः सन्ति वा इति तद् द्रष्टव्यम्। भवितुम् अर्हति महोदय। तमिळ् भाषायां बडवा इति गालि। न न, अरे वो तो हिंदी में भी है वो हिंदी में उसका भ है, भड़वा तत् साउथ प्रति तत् क्वचित् बडवा। दक्षिणे महाप्राणस्य अल्पप्राणम् उच्चारयन्ति, अतः तत्र बकारस्य बकारः जातः। तत्तु सर्वत्र अस्ति। नहीं नहीं, उसका तो बहुत दुष्ट अर्थ है। तद् नास्ति अत्र। अस्तु। साउथ मध्ये बडवा, अथवा हिन्द्यामपि भडवा इति वदन्ति। तत्र बडवा इति कर्णाटके अपि वदन्ति, भवती अपि उक्तवती, केरले अपि वदन्ति स्म। तर्हि आन्ध्रे किमर्थं न स्यात्, तेलङ्गानायाम् अस्तु अस्तु। अच्छा न भावप्रकाश बडवा रूपिणी, बडवा रूपधारिणी सूर्यपत्नी संज्ञा। आह, आह, सूर्यपत्नी संज्ञा किञ्चित् इति लब्धम्, अस्ति। किञ्चित् लब्धम्। मार्कण्डेयपुराणे अपि अस्ति, कश्चन सूर्यस्य पत्नी अस्ति, काचित् तस्याः। बडवा, तया बडवा रूपम् अस्ति तु अर्थः तत्रापि घोटकी एव। परन्तु तस्य काचित् एका पत्नी अस्ति, सा बडवा रूपम् अपि धरति अस्तु अस्तु, तद् इदानीं प्रकृतम् आगच्छामः। अत्र बाडवं करणे स्त्रियां घौटकाग्नौ नपुंसक भवतु, किमपि भवतु। तर्हि अत्र किं का व्युत्पत्तिः उच्यते? बडवायां भवः। अस्तु, सूर्यस्य पत्नी स्यात् वा न ज्ञायते वा, तत्तु द्रष्टव्यम्। इतोपि पुराणानि अत्र द्रष्टव्यानि। सूर्यस्य काचित् पत्नी, तस्यामपि यः एषः अग्निः भवति। सूर्यः स्वयमेव अग्निरूपः खलु। तर्हि तस्य पत्न्याः अथवा पत्नी वा किमर्थम् अग्निरूपिणी न स्यात् इति। नाम एषः एकः फैर् फैर् पौराणिककथाप्रसङ्गः। वस्तुतः सूर्यः कः? सूर्यः अग्निरूपः, अग्निगोलपिण्डविशेषः एव, तावदेव।
तस्य सप्त शिखाः सप्त ज्वालाः नाम एवमेव तस्य सप्त जिह्वाः भवन्ति इति तस्य भिन्नभिन्नप्रकाराणां वर्णनं कथनम् एव। विज्ञानदृष्ट्या पश्यामः चेत् सूर्यः एकः जडग्रहः, सजीवग्रहः न, परन्तु पौराणिकदृष्ट्या पश्यामः यदि तस्य एकं देवरूपमपि अस्ति, सा एका चेतना अपि अस्ति इत्यपि अस्ति, अतः कथञ्चिदपि अर्थः तु गृहीतुं शक्यते। अस्तु, बडवा शब्दात् तर्हि अण् कृतः, बाडव इति शब्दः सिद्धः, तस्य भिन्नभिन्नलिङ्गानि अत्र भिन्नभिन्न अर्थाः च अस्माभिः दृष्टाः एव। बडवानलः, बडवायाः अनलः षष्ठीतः समासः अस्ति, बडवानलः। तर्हि बडवा शब्दस्य तु बहवः अर्थाः भवन्ति इति अस्माभिः दृष्टमेव। आधाराधेयभाव एव सम्बन्धत्वेन षष्ठ्यर्थः। नाम अत्र बडवायाः इति कः अर्थः षष्ठ्याः इति चेत् आधाराधेयभावे एव, नाम आधारः कः अत्र बडवा, आधेयः कः अनलः, अनयोः आधाराधेयभावे सत्येव सम्बन्धत्वेन षष्ठ्यर्थः, नाम अनयोः सम्बन्धः अस्ति, तं सम्बन्धं वक्तुम् अत्र, नाम आधेयस्य आधारस्य च सम्बन्धं वक्तुम् अत्र षष्ठी प्रयुज्यते, अतः तां षष्ठीं पुरस्कृत्य अत्र समासः क्रियते इति भावः। इति त्रीणि बडवाग्नयः इति भावः। समीचीनं। कश्चन प्रश्नः चेत् वदन्तु मम, अन्यथा अहम् इदानीं गच्छामि महोदय, गोसेवा। बाडवा बडवा इति व्युत्पत्ति अपि रुचिकरी महोदय। तत्र बल धातुं हा हा लकार इति डत्वे परिणम्यते। एवमेवं डलयोरभेदः इत्यपि अस्ति, यथा भवयोरभेदः तद् डलयोरभेदः अपि अस्ति। तथा तथा। सम्यक्। अन्यत् मान्यः? अस्तु तर्हि महोदय, समूहे कश्चन प्रश्नः स्थापितः अस्तु, महोदय। अवश्यम् अवश्यम् अहं तत्र दृष्ट्वा उत्तरं वदिष्यामि। दास्यतु महोदय, धन्यवादः। उत्तरं किमुक्तम्? उत्तर के आगे कोई क्रियापद बोली, आपने क्या बोली? दास्यति इति उक्तं वा? न सः एव वदेत्, किम् उक्तवान् महोदय? हरि ओम्, कुत्र गतवान्? भवान् म्यूट् अस्ति भोः रजनीश् जी। न न महोदय, अत्र एव अस्मि। भवतः क्रियापदं किम् उक्तं तद् पुनः वदतु। महोदय, अहं दास्यतु इति उक्तवान् वा, किम् उक्तवान्, न किमपि? न महोदय, मया उक्तः दास्यतु। तद अशुद्धम, वो तो रोंग लकार बना दिया आपने, नया लकार आविष्कृत कर अहं दा रोंग लकार। महोदय, शुद्धिं करोतु महोदय, शुद्धिं करोतु। दास्यति इति हासाय नाम वदामि, हासाय दास्यतु वदामि। लोट् लोट् लुङ् लकार। लिट और लोट को आपने मिश्रित करके एक नया लकार आविष्कृत। अहं चिन्तयामि कदाचित् अहम् एकं चाटुचणकं लेखिष्यामि इति। लृङ् द्वादशोऽपि लृङ् कैश्चित् स्मृतः लकार। अस्तु अस्तु, भवतु भवतु। शुभदिनं। महोदय, हाँ जी, शुद्धिं करोतु, शुद्धिं करोतु। दास्यति तावदेव, अथवा ददातु अस्तु, तावदेव। ददातु। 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 सम्यक् सम्यक्, लकार धन्यवादः महोदय। लोटः कालेन सम्बन्धः नास्ति, यथा लट् तु वर्तमानेन आम् सम्बन्धः, सः आम् तेन आम् सम्बन्धः, अमुकः तेन सम्बन्धः, अत्र कालेन सम्बन्धः आम्। नास्ति, अत्र तु न भिन्नः एव म- अर्थः। अस्तु मम मम मनसि भ्रमः जातः महोदय, अस्तु अस्तु। क्षम्यताम्। अस्तु। ॐ महोदय, यस्य, हाँ जी हाँ जी, क्षम्यतां, न वदतु। तत्र बडवाग्निः तु अग्निशब्दः एव पृथक्तया किमर्थं लिखितं तत्र अग्नेः अग्निभेदविशेषः तावदेव। अग्निकणः अग्नितपः। बडवायाः अग्निः अस्ति। अग्रे गत्वा बहूनि पदानि एवम् सन्ति, अग्निज्वाला इति अपि ज्वाला। आम् आम्, अस्तु अस्तु बहुविधम् अस्ति अग्रे अग्निप्रपञ्चनम्। अस्तु अस्तु महोदय, एवम्। धन्यवादः। अस्माकम् उदरे अपि उदराग्निः अपि आगच्छेत् कदाचित्, वैश्वानरः जठराग्निः। वैश्वानरः अपि एवम् अस्ति अस्ति किल? चेत् अस्तु अस्तु। अस्तु, मङ्गलं कुरु। ॐ यस्य ज्ञानदया सिन्धोरगाधस्य अनगाधः सेव्यतामक्षयो धीरा सश्रिये चामृताय च। अस्तु मान्यः। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य एषः पञ्चपञ्चाशः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमविषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः। भवन्तः अपि स्वकीयं जठराग्निं रक्षन्तु, जठरानलं रक्षन्तु, सम्यक् खादन्तु, स्वस्थाः भवन्तु इति सम्प्रार्थ्य अग्निविषये इतोपि विस्तरेण अग्रिमेषु पाठेषु पठिष्यामः। कः पाठः सम्पन्नः?
पञ्चपञ्चाशः पञ्चपञ्चाशत् षट्पञ्चाशश्च श्लोकः अस्ति। हा हा शुभदिनं मान्यः, नमो नमः। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय।